सर्वेषां नमस्कारः। सर्वेषां कृते श्रीरामनवमी शुभाशयाः। रामायणम् आदिकाव्यमस्ति। रामायणस्य रचयिता वाल्मीकिमहर्षिः। रामायणे चतुर्विंशतिसहस्रश्लोकाः सन्ति। सप्तकाण्डाः सन्ति। ते बालकाण्डः, अयोध्यकाण्डः, अरण्यकाण्डः, किष्किन्धाकाण्डः, सुन्दरकाण्डः, युद्धकाण्डः, उत्तरकाण्डः। रामायणं श्रीरामस्य जीवकथां वर्णयति। श्रीरामस्य राज्यम् अयोध्या। श्रीरामस्य पिता दशरथः, माता कौसल्यादेवी, सहोदराः भरतः, लक्ष्मणः, शत्रुघ्नः, पत्नी सीता, पुत्रौ लवः, कुशः, रामभक्तः आञ्जनेयः। श्रीरामः धर्मपालकः, सत्यवादी, आदर्शपुत्र, आदर्शराजा, आदर्शमानवः च आसीत्। इदानीं वयम् एकस्वरी रामायणं पठामः। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्कापुरीदहनं पश्चात् रावणकुम्भकर्णहननम् एतद्धि रामायणम्। श्रीराम राम रामेति रमे रामे सहस्रनाम तत्तुल्यं राम नाम वरानने।